आदिशङ्करास् स्वात्मनिरूपणम् गणपतिध्यानम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीमहागणाधिपतये नमः। गुरुध्यानम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शिवादिगुरुभ्यो नमः। अथ आदिशङ्करास् स्वात्मनिरूपणम्। श्लोका 1। श्रीगुरुचरणद्वन्द्वं वन्देऽहं मथितदुस्सहद्वन्द्वं भ्रान्तिग्रहोपशान्तिं पांसुमयं यस्य भसितमातनुते। श्लोका 2। देशिकवरं दयालुं वन्देऽहं निहतनिखिलसन्देहं यच्चरणद्वयमद्वयम् अनुभवम् उपदिशति तत्पदस्यार्थम्। श्लोका 3। संसारदावपावकसन्तप्तः सकलसाधनोपेतः स्वात्मनिरूपणनिपुणैर्वाक्यैः शिष्यः प्रबोध्यते गुरुणा। श्लोका 4। अस्ति स्वयम् इति अस्मिन्नर्थे कस्यास्ति संशयः पुंसः अत्रापि संशयच्छेत् संशयितायः स एव भवसि त्वम्। श्लोका 5। नाहमिति वेत्ति योऽसौ सत्यं ब्रह्मैव वेत्ति नास्तीति अहमस्मीति विजानन् ब्रह्मैवासौ स्वयं विजानाति। श्लोका 6। ब्रह्म त्वमेव तस्मान्नाहं ब्रह्मेति मोहमात्रमिदं मोहेन भवति भेदः क्लेशाः सर्वे भवन्ति तन्मूलाः। श्लोका 7। न क्लेशपञ्चकमिदं भजते कृतकोशपञ्चकविवेकः अत एव पञ्चकोशान् कुशलधियः सन्ततं विचिन्वन्ति। श्लोका 8। अन्नप्राणमनोमयविज्ञानानन्द पञ्चकोशानाम् एकैकान्तरभाजां भजति विवेकात् प्रकाशतामात्मा। श्लोका 9। वपुरिदम् अन्नमयाख्यः कोशो नात्मा जडो घटप्रायः प्रागुत्पत्तेः पश्चात्तदभावस्यापि दृश्यमानत्वात्। श्लोका 10। कोशः प्राणमयोऽयं वायुविशेषो वपुष्यवच्छिन्नः अस्य कथमात्मता स्यात् क्षुत्तृष्णाभ्याम् उपयेशः पीडाम्। श्लोका 11। कुरुते वपुष्य हन्तां गोहादौ यः करोति ममतां च रागद्वेषविधेयो नासावात्मा मनोमयः कोशः। श्लोका 12। सुप्तौ स्वयं विलीना बोधे व्याप्ता कलेवरं सकलम् विज्ञानशब्दवाच्या चित्प्रतिबिम्बो न बुद्धिरप्यात्मा। श्लोका 13। सुप्तिगतैः सुखलेशैरभिमनुते यः सुखी भवामीति आनन्दकोशनामा सोऽहङ्कारः कथं भवेदात्मा।
श्लोका 14 यः स्फुरति बिम्बभूतः स भवेदानन्द एव सकलात्मा प्रागूर्ध्वमपि च सत्त्वादविकारित्वाद बाध्यमानत्वात् श्लोका 15 अन्नमयादेरस्मादपरं यदि नानुभूयते किञ्चित् अनुभवितान्नमयादेरस्तीत्यस्मिन् कश्चिदपलापः श्लोका 16 स्वयमेवानुभवत्वाद्यध्यप्येतस्य नानुभाव्यत्वम् सकृदप्यभावशङ्का न भवेद् बोधस्वरूपसत्तायाः श्लोका 17 अनुभवति विश्वमात्मा विश्वेनासौ न चानुभूयेत न खलु प्रकाश्यतेऽसौ विश्वमशेषं प्रकाशयन् भानुः श्लोका 18 तदिदं तादृशमीदृशम् एतावत्तावदिति च यन्न भवेत् ब्राह्म तदित्यवभेदयं नो चेद्विषयो भवेत् परोक्षं च श्लोका 19 इदमिदमिति प्रतीते वस्तुनि सर्वत्र भाद्यमानेऽपि अनदिमबाध्यं तत्त्वं सत्त्वादेतस्य न च परोक्षत्वम् श्लोका 20 नावेद्यमपि परोक्षं भवति ब्रह्मा स्वयं प्रकाशत्वात् सत्यं ज्ञानमनन्तं ब्रह्मेत्येतस्य लक्षणं प्रतथे श्लोका 21 सति कोशशक्त्युपाधौ सम्भवतस्तस्य जीवतेश्वरते नो चेत्तयोरभावाद्विगत विशेषं विभाति निजरूपम् श्लोका 22 सति सकलदृश्यबाधे न किमप्यस्तीति लोकसिद्धं चेत् यन्न किमपीति सिद्धं ब्रह्म तदेवेति वेदतः सिद्धम् श्लोका 23 एवं महिरहितानां तत्त्वमसीत्यादि वाक्यचिन्तनया प्रतिभात्येष परोक्षवदात्मा प्रत्यक्प्रकाशमानोऽपि श्लोका 24 तस्मात् पदार्थशोधनपूर्वं वाक्यस्य चिन्तयन्नर्थम् देशिकदयाप्रभावादपरोक्षयति क्षणेन चात्मानम् श्लोका 25 देहेन्द्रियादिधर्मान् आत्मन्यारोपयन्न भेदेन कर्तृत्वाद्यभिमानी बोधः स्यात्त्वं पदस्य वाच्योऽर्थः श्लोका 26 देहस्य चेन्द्रियाणां साक्षी तेभ्यो विलक्षणत्वेन प्रतिभाति योऽवबोधः प्रोक्तोऽसौ त्वं पदस्य लक्ष्योऽर्थः श्लोका 27 वेदावसानवाचा संवेद्यं सकलजगदुपादानम् सर्वज्ञताध्युपेतं चैतन्यं तत्पदस्य वाच्योऽर्थः श्लोका 28 विविधोपाधिविमुक्तं विश्वातीतं विशुद्धमद्वैतम् अक्षरम् अनुभववेद्यं चैतन्यं तत्पदस्य लक्ष्योऽर्थः श्लोका 29 सामानाधिकरण्यं तदनु विशेषणविशेष्यता चेति अथ लक्ष्यलक्षकत्वं भवति पदार्थात्मनां च सम्बन्धः श्लोका 30
एकत्र वृत्तिरर्थे शब्दानां भिन्नवृत्तिहेतूनां समानाधिकरण्यं भवतीत्येवं वदन्ति लाक्षणिकाः। श्लोक 31 प्रत्यक्त्वपरोक्षत्वे परिपूर्णत्वं च सिद्धितीयत्वम् इतरेतरं विरुद्धं तत इह भवितव्यमेव लक्षणया। श्लोक 32 मानान्तरोपरोधान् मुख्यार्थस्य परिग्रहे जाते मुख्या विनाकृतेऽर्थे या वृत्तिः सैव लक्षणा प्रोक्ता। श्लोक 33 निखिलमपि वाच्यमर्थं त्यक्त्वा वृस्तितदन्वितेऽन्यार्थे जहतीति लक्षणा स्याद् गंगायां घोषवादिह न ग्राह्या। श्लोक 34 वाच्यार्थमत्यजन्त्या यस्या वृत्तेः प्रवृत्तिरन्यार्थे इयमजहतीति कथिता शोणो धावति वदत्र न ग्राह्या। श्लोक 35 जहद जहतीति सा स्याद्ध्या वाच्यार्थैकदेशमपहाय बोधयति चैकदेशं सोऽयं द्विज इति वदाश्रयेदेनाम्। श्लोक 36 सोऽयं द्विज इति वाक्यं त्यक्त्वा प्रत्यक्परोक्षदेशाढ्यं द्विजमात्रलक्षकत्वात् कथयत्यैक्यं पदार्थयोरुभयोः। श्लोक 37 तद्वत्तत्त्वमसीति त्यक्त्वा प्रत्यक्परोक्षतादीनि चिद्वस्तु लक्षयित्वा बोधयति स्पष्टमसि पदेनैक्यम्। श्लोक 38 इत्थं बोधितमर्थं महता वाक्येन दर्शितैक्येन अहमित्यपरोक्षयतां वेदो वेदयति वीतशोकत्वम्। श्लोक 39 प्रायः प्रवर्तकत्वं विधिवचसां लोकवेदयोदृष्टं सिद्धं बोधयतोऽर्थं कथमिव तद्भवति तत्त्वमस्यादेः। श्लोक 40 विधिरेव न प्रवृत्तिन्त जनयत्यभिलषित वस्तुबोधोऽपि राजा याति सुदो भूदिति बोधेन प्रवर्तते लोकः। श्लोक 41 ऐक्यपरैः श्रुतिवाक्यैरात्मा शश्वत्प्रकाश्यमानोऽपि देशिकदयाविहीनैः अपरोक्षयितुं न शक्यते पुरुषैः। श्लोक 42 विरहितकाम्यनिषिद्धो विहितानुष्ठाननिर्मलस्वान्तः भजति निजमेव बोधं गुरुणा किमिति त्वया न मन्तव्यम्। श्लोक 43 कर्मभिरेव न बोधः प्रभवति गुरुणा विना दयानिधिना आचार्यवान् हि पुरुषो वेदेत्यर्थस्य वेदसिद्धत्वात्। श्लोक 44 वेदोनादितया वा यद्वा परमेश्वरप्रणीततया भवति परमं प्रमाणं बाधो नास्ति स्वतश्च परतो वा। श्लोक 45 नापेक्षते यदन्यद्यद् अपेक्षन्ते अखिलानि मानानि वाक्यं तन्निगमानां मानं ब्रह्माद्यतीन्द्रियावगतौ। श्लोक 46 मानं प्रबोधयन्तं बोधं मानेन ये बुभुत्सन्ते येदोभिरेव दहनं दग्धुं वाञ्छन्ति ते महात्मानः।
श्लोका 47 वेदो नादिरमुष्य व्यञ्जक ईशः स्वयं प्रकाशात्मा तदभिव्यक्तिमुदीक्ष्य प्रोक्तोऽसौ सूरिभिः प्रमाणमिति। श्लोका 48 रूपाणाम् अवलोके चक्षुः इवान्यन्न कारणं दृष्टम् तद्वद् अदृष्टावगतौ वेदवदन्यो न वेदको हेतुः। श्लोका 49 निगमेषु निश्चितार्थं तन्त्रे कश्चिद्यदि प्रकाशयति तदिदमनुवादमात्रं प्रामाण्यं तस्य सिद्ध्यति न किञ्चित्। श्लोका 50 अंशद्वयवति निगमे साधयति द्वैतमेव कोऽप्यंशः अद्वैतमेव वस्तु प्रतिपादयति प्रसिद्धमपरोंशः। श्लोका 51 अद्वैतम् एव सत्यं तस्मिन् द्वैतं न सत्यमध्यस्थम् रजतमिव शुक्तिकायां मृगतृष्णायामिवोदक स्फुरणम्। श्लोका 52 आरोपितं यदि स्याद् अद्वैतं वास्त्ववस्तुनि द्वैते तदयुक्तमेव यस्मात् सत्येऽध्यासो भवत्यसत्यानाम्। श्लोका 53 यद्ध्यारोपणम् उभयोस्तद्व्यतिरिक्तस्य कस्यचिद् अभावात् आरोपणं न शून्ये तस्माद् अद्वैतसत्यता ग्राह्या। श्लोका 54 प्रत्यक्षाध्यनवगतं श्रुत्या प्रतिपादनीयम् अद्वैतम् द्वैतं न प्रतिपाद्यं तस्य स्वत एव लोकसिद्धत्वात्। श्लोका 55 अद्वैतं सुखरूपं दुस्सह दुःखं सदा भवेद्वैतं यत्र प्रयोजनं स्यात् प्रतिपादयति श्रुतिस्तदेवासौ। श्लोका 56 निगमगिरा प्रतिपाद्यं वस्तु यदानन्दरूपम् अद्वैतम् स्वाभाविकं स्वरूपं जीवत्वं तस्य केचन ब्रुवते। श्लोका 57 स्वाभाविकं यदि स्याद् जीवत्वं तस्य विशदविज्ञप्तेः सकृदपि न तद्विनाशं गच्छेद् उष्णप्रकाशवद्वह्नेः। श्लोका 58 यद्वदयो रसविद्धं काञ्चनतां याति तद्वदेवासौ जीवः साधनशक्त्या परतां यातीति केचिदिच्छन्ति। श्लोका 59 तदिदं भवति न युक्तं गतवति तस्मिंश्चिरेण रसवीर्ये प्रतिपद्यते प्रणाशं हैमो वर्णोऽप्ययः समारूढः। श्लोका 60 जीवत्वम् अपि तथेदं बहुविधसुखदुःखलक्षणोपेतम् गतमिव साधनशक्त्या प्रतिभात्येव प्रयाति न विनाशम्। श्लोका 61 तस्मात् स्वतो यदि स्याज्जीवः सततं स एव जीवः स्यात् एवं यदि परमात्मा परमात्मैवायमिति भवेद्युक्तम्। श्लोका 62 यदि वा परेण साम्यं जीवश्चेद्भजति साधनबलेन कालेन तदपि कियता नश्यत्येवेति निश्चितं सकलैः। श्लोका 63 तस्मात् परं स्वकीयं देहं मोहात्मकं च संसारम्
स्वज्ञानेन ग्रसित्वा पूर्णः स्वयमेव शिष्यते नान्यत्। श्लोका 64। सत्यं ज्ञानमनन्तं प्रकृतं परमात्मरूपमद्वैतम् अवबोधयन्ति निखिलाः श्रुतयः स्मृतिभिः समं समस्ताभिः। श्लोका 65। अद्वैतबोधकानां निखिलानां निगमवाक्यजालानां वाक्यान्तराणि सकलान्यभिधीयन्ते अस्य शेषभूतानि। श्लोका 66। यस्मिन्मिहिरवदुदिते तिमिरवदपयान्ति कर्तृतादीनि ज्ञानं विरहितभेदं कथमिव तद्भवति तत्त्वमस्यादेः। श्लोका 67। कर्मप्रकरणनिष्ठं ज्ञानं कर्माङ्गमिष्यते प्राज्ञैः भिन्नप्रकरणभाजः कर्माङ्गत्वं कथं भवेज्ञप्तेः। श्लोका 68। अधिकारिविषयभेदौ कर्मज्ञानात्मकाउभौ काण्डौ एवं सति कथमनयोरङ्गाङ्गित्वं परस्परं घटते। श्लोका 69। ज्ञानं कर्मणि न स्याज्ञाने कर्मेदमपि तथा न स्यात् तत्कथमनयोरुभयोः तपनतमोवत्समुच्छयो घटते। श्लोका 70। तस्मान् मोहनिवृत्तौ ज्ञानं न सहायमन्यदर्थयते यद्वद्धनतरतिमिर प्रकरपरिध्वंसने सहस्रांशुः। श्लोका 71। ज्ञानं तदेवममलं साक्षी विश्वस्य भवति परमात्मा सम्बध्यते न धर्मैः साक्षी तैरेव सच्चिदानन्दः। श्लोका 72। रज्ज्वादेरुरगाध्यैः सम्बन्धवदस्य दृश्यसम्बन्धः सततमसङ्गोऽयमिति श्रुतिरप्यमुमर्थमेव साधयति। श्लोका 73। कर्तृ च कर्म च यस्य स्फुरति ब्रह्मैव तन्न जानाति यस्य न कर्तृ न कर्म स्फुटतरमयमेव वेदितुं क्रमते। श्लोका 74। कर्तृत्वादिकमेतन् मायाशक्त्या प्रपद्यते निखिलम् इति केचिदाहुरेषा भ्रान्तिः ब्रह्मातिरेकतो नान्यत्। श्लोका 75। तस्मिन् ब्रह्मणि विदिते विश्वमशेषं भवेदिदं विदितम् कारणं हृदि विदितायां घटकरकाध्या यथावगम्यन्ते। श्लोका 76। तदिदं कारणमेकं विगतविशेषं विशुद्धचिद्रूपम् तस्मात् सदेकरूपान् मायोपहितादभूदिदं विश्वम्। श्लोका 77। कारणमसद् इति केचित् कथयन्त्यसतो भवेन्न कारणता अङ्कुरजननी शक्तिः सति खलु बीजे समीक्ष्यते सकलैः। श्लोका 78। कारणम् असदिति कथयन् वन्ध्यापुत्रेण निर्वहेत् कार्यम् किं च मृगतृष्णिकाम्भः पीत्वोदन्यां महीयसीं शमयेत्। श्लोका 79। यस्मान्न सोऽयमसतो वादः सम्भवति शास्त्रयुक्तिभ्याम् तस्मात् सदैव तत्त्वं सर्वेषां भवति कारणं जगताम्। श्लोका 80।
जगदाकारतयापि प्रथते गुरुशिष्यविग्रहतयापि ब्रह्माकारतयाति प्रतिभातीदं परात् परं तत्त्वम्। श्लोक 81। सत्यं जगदिति भानं संसृतये स्याद् अपक्वचित्तानाम् तस्मादसत्यमेतन्निखिलं प्रतिपादयन्ति निगमान्ताः। श्लोक 82। परिपक्वमानसानां पुरुषवराणां पुरातनैः सुकृतैः ब्रह्मैवेदं सर्वं जगदिति भूयः प्रबोधयत्येषः। श्लोक 83। अनवगतकाञ्चनानां भूषणधीरेव भूषणे हैमे एवम् अविवेकभाजां जगति जनानां न तात्विकी धिषणा। श्लोक 84। अहमालम्बनसिद्धं कस्य परोक्षं भवेदिदं ब्रह्मा तदपि विचारविहीनैः अपरोक्षयितुं न शक्यते मुग्धैः। श्लोक 85। अहम् इदमिति च मतिभ्यां सततं व्यवहरति सर्वलोकोऽपि प्रथमा प्रतीचि चरमा निवसति वपुरिन्द्रियादिबाह्यार्थे। श्लोक 86। वपुरिन्द्रियादिविषये याहं बुद्धिर्महत्यसौ भ्रान्तिः तद्बुद्धिरतस्मिन् नित्यध्यासत्वेन शास्यमानत्वात्। श्लोक 87। तस्माद् अशेषसाक्षी परमात्मैवाहमर्थ इत्युचितम् अजडवदेव जडोऽयं सत्सम्बन्धाद्भवत्यहङ्कारः। श्लोक 88। तस्मात् सर्वशरीरेषु अहमित्येव भासते स्पष्टः यः प्रत्ययो विशुद्धस्तस्य ब्रह्मैव भवति मुख्योऽर्थः। श्लोक 89। गोशब्दार्थो गोत्वं तदपि व्यक्तिः प्रतीयतेऽर्थतया अहमर्थः परमात्मा तद्वद्भ्रान्त्या भवत्यहङ्कारः। श्लोक 90। दग्धृत्वादिकमयसः पावकसङ्गेन भासते यद्वत् तद्वच्चेतनसङ्गादहमी प्रतिभान्ति कर्तृतादीनि। श्लोक 91। देहेन्द्रियादिदृश्यव्यतिरिक्तं विमलमतुलमद्वैतम् अहम् अर्थ इति विदित्वा तद्व्यतिरिक्तं न कल्पयेत् किञ्चित्। श्लोक 92। यद्वत् सुखदुःखानाम वयवभेदादनेकता देहे तद्वदिहासति भेदेऽपि अनुभववैविध्यमात्मनामेषाम्। श्लोक 93। किमिदं किमस्य रूपं कथमिदम् आसीदमुष्यको हेतुः इति न कदापि विचिन्त्यं चिन्त्यं मायेति धीमता विश्वम्। श्लोक 94। दन्तिनि दारुविकारे दारुतिरो भवति सोऽपि तत्रैव जगति तथा परमात्मा परमात्मन्यपि जगत्तिरोधत्ते। श्लोक 95। आत्ममये महति पठे विविध जगच्चित्रमात्मना लिखितम् स्वयमेव केवलमसौ पश्यन् प्रमुदं प्रयाति परमात्मा। श्लोक 96। चिन्मात्रम्
अमलम् अक्षयमद्वयम् आनन्दमनुभवारूढम् ब्रह्मैवास्ति तदन्यन् न किमप्यस्तीति निश्चयो विदुषाम्। श्लोक 97। व्यवहारस्य दशेयं विद्या विद्येति भेदपरिभाषा नास्त्येव तत्त्वदृष्टा तत्त्वं ब्रह्मैव नान्यदस्त्यस्मात्। श्लोक 98। अस्त्यन्यदिति मतं चेत्तदपि ब्रह्मैतदस्तितारूपम् व्यतिरिक्तमस्तिताया नास्तितया शून्यमेव तत्सिद्धम्। श्लोक 99। तत्त्वावबोधशक्त्या सुस्थितया बाधितापि सा माया आदेहपातमेषा मा भात्यात्मानमपि निजं विदुषाम्। श्लोक 100। येष विशेषो विदुषां पश्यन्तोऽपि प्रपञ्चसंसारम् पृथगात्मनो न किञ्चित् पश्येयुः सकलनिगमनिर्णीतात्। श्लोक 101। किं चिन्त्यं किमचिन्त्यं किं कथनीयं किमप्यकथनीयम् किं कृत्यं किमकृत्यं निखिलं ब्रह्मेति जानतां विदुषाम्। श्लोक 102। निखिलं दृश्यविशेषं दृग्रूपत्वेन पश्यतां विदुषाम् बन्धो नापि न मुक्तिर्न परात्मत्वं न चापि जीवत्वम्। श्लोक 103। असकृदनुचिन्तितानाम् अव्याहत चरनिजोपदेशानाम् प्रमाण्यपरमसीम्नां निगमनमिदमेव निखिलनिगमानाम्। श्लोक 104। इति बोधितः स गुरुणा शिष्यो हृष्टः प्रणम्य तं पदयोः सानुभवसिद्धमर्थं स्वयमेवान्तर्विचारयामास। श्लोक 105। अजरोऽहमक्षरोऽहं प्राज्ञोऽहं प्रत्यगात्मबोधोऽहम् परमानन्दमयोऽहं परमशिवोऽहं भवामि परिपूर्णः। श्लोक 106। अद्योऽहमात्मभाजा आत्मानन्दानुभूतिरसिकोऽहम् आबालगोपमखिलैः अहमित्यनुभूयमानमहिमाहम्। श्लोक 107। इह परसुखविमुखोऽहं निजसुखबोधानुभूतिभरितोऽहम् इति मतिदूरतरोऽहं भावेतरसुखनिषक्तचित्तोऽहम्। श्लोक 108। ईशोऽहम् ईश्वराणाम् ईर्ष्याद्वेषानुषङ्गरहितोऽहम् ईक्षणविषयमतीनाम् ईप्सितपुरुषार्थसाधनपरोऽहम्। श्लोक 109। उदयोऽहम् एव जगताम् उपनिषदुध्यानकृतविहारोऽहम् उद्वेलशोकसागर बाडभमुखहव्यवाहनार्चिरहम्। श्लोक 110। ऊर्जस्वल निजविभवैः ऊर्ध्वम् अधस्तिर्यग् अश्नुवानोऽहम् ऊहापोह विचारैः उररीकृतवत् प्रतीयमानोऽहम्। श्लोक 111। ऋषिरहं ऋष्यगणोऽहं दृष्टिरहं दृश्यमानमहमेव वृद्धिरहं वृद्धिरहं तृप्तिरहं
तृप्तिदीपदीप्तिरहम् श्लोक 112 एकोऽहम् एतदीदृशमेवम् इति स्फुरितभेदरहितोऽहम् येष्टव्योऽहम् अनिहैरन्तः सुकृतानुभूतिभूतोऽहम् श्लोक 113 ऐक्यावभासकोऽहम् वाक्यपरिज्ञानपावनम् अतीनाम् ऐशमहम् एव तत्त्वम् नैषतमः प्रायमोहमिहिरोऽहम् श्लोक 114 ओजोऽहम् ओषधीनाम् ओतप्रेतायमान भुवनोऽहम् ओङ्कारसारसोल्लसदात्मा सुखामोदमत्तभृङ्गोऽहम् श्लोक 115 औषधमहम् अशुभानामौपाधिकधर्मजालरहितोऽहम् औदार्यातिशयोऽहम् विविधचतुर्वर्गवितरणपरोऽहम् श्लोक 116 अङ्कुशमहमखिलानाम् महत्तया मत्तवारणेन्द्राणाम् अम्बरमिव विमलोऽहम् शम्भररिपूजात विकृतिरहितोऽहम् श्लोक 117 अस्तविकल्पमतीनाम् अस्खलदुपदेशगम्यमानोऽहम् अस्थिरसुखविमुखोऽहम् सुस्थिरसुखबोधसम्पदुचितोऽहम् श्लोक 118 करुणारसभरितोऽहम् कबलितकमलासनादिलोकोऽहम् कलुषाकृतिविधुरोऽहम् कल्मषसुकृतोफले परिहितोऽहम् श्लोक 119 खानामगोचरोऽहम् खातीतोऽहम् खपुष्पभवगोऽहम् खलजनदुरासदोऽहम् खण्डज्ञानापनोदनपरोऽहम् श्लोक 120 गलितद्वैतकथोऽहम् देही भवदखिलमूलहृदयोऽहम् गन्तव्योऽहम् अनिहैर्गत्या गतिरहितपूर्णबोधोऽहम् श्लोक 121 घनतरविमोहतिमिरप्रकरप्रध्वंसभानुनिकरोऽहम् घटिकावासर रजनीवत्सर युगकल्पकालभेदोऽहम् श्लोक 122 चरदचरदात्मकोऽहम् चतुरमतिश्लाघनीयचरितोऽहम् चपलजनदुर्गमोऽहम् चञ्चलभवजलधिपारदेशोऽहम् श्लोक 123 छन्दस्सिन्धुनिगूढज्ञानसुखास्वादमोदमानोऽहम् छलपदविहितमतीनाम् छन्नोऽहम् शान्तिमार्गगम्योऽहम् श्लोक 124 जलजासनादिगोचरपञ्चमहाभूतमूलभूतोऽहम् जगदानन्दकरोऽहम् जन्मजरामरणरोगरहितोऽहम् श्लोक 125 झङ्कृति हुङ्कृति शिञ्जितबृंहितमुखविविधनादभेदोऽहम् झटिति घटितात्मवेदनदीप परिस्फुरितहृदयभवनोऽहम् श्लोक 126 ज्ञानमहम् ज्ञेयमहम् ज्ञाताहम् ज्ञानसाधनगणोऽहम् ज्ञातृज्ञानज्ञेयविनाकृतम् अस्तित्वमात्रमेवाहम् श्लोक 127 तत्त्वातीतपदोऽहम् तनुरहम् अस्मीति भावरहितोऽहम् तामसधुरदिगमोऽहम् तत्त्वम् पदबोधबोध्यहृदयोऽहम्
श्लोका 128 दैवत दैत्य निशाचर मानवतिर्यं महीधरादिरहं देहेन्द्रियरहितोऽहं दक्षिणपूर्वादि दिग्विभागोऽहम् श्लोका 129 धर्माधर्ममयोऽहं धर्माधर्मादिबन्धरहितोऽहम् धार्मिकजनसुलभोऽहं धन्योऽहं धातुरादिभूतोऽहम् श्लोका 130 नामादिविरहितोऽहं नरकस्वर्गापवर्गरहितोऽहम् नादान्तवेदितोऽहं नानाविधनिखिलनिगमसारोऽहम् श्लोका 131 परजीवभेदबाधक परमार्थज्ञानशुद्धचित्तोऽहम् प्रकृतिरहं विकृतिरहं परिणतिरहम् अस्मि भागधेयानाम् श्लोका 132 हणधरभूधर वारणविग्रह विधृतप्रपञ्चसारोऽहम् फालतलोदितलोचन पावकपरिभूतपञ्चबाणोऽहम् श्लोका 133 बद्धो भवामि नाहं बन्धान्मुक्तस्तथापि नैवाहं बोध्यो भवामि नाहं बोधोऽहं नैव बोधको नाहम् श्लोका 134 भक्तिरहं भजनमहं भुक्तिरहं भुक्तिमुक्तिरहमेव भूतानुशासनोऽहं भूतभवद्भव्यमूलभूतोऽहम् श्लोका 135 मान्योऽहम् अस्मि महतां मन्दमती नाम माननीयोऽहम् मदरागमानमोहित मानसदुर्वासना दुरापोऽहम् श्लोका 136 यजन यजमान याजक यागमयोऽहम् यमादिरहितोऽहम् यमवरुण यक्षवासव राक्षस मरुदीश वह्निरूपोऽहम् श्लोका 137 रक्षाविधान शिक्षा वीक्षित लीलावलोकमहिमाहम् रजनीदिवस विराम स्फुरदनुभूति प्रमाण सिद्धोऽहम् श्लोका 138 लक्षण लक्ष्यमयोऽहम् लाक्षणिकोऽहम् लयादिरहितोऽहम् लाभालाभमयोऽहम् लब्धव्यानामलभ्यमानोऽहम् श्लोका 139 वर्णाश्रमरहितोऽहं वर्णमयोऽहम् वरेण्यगण्योऽहम् वाचामगोचरोऽहं वचसामर्थेन गम्यमानोऽहम् श्लोका 140 शमदमविरहितमनसां शास्त्रशतैरप्यगम्यमानोऽहम् शरणमहमेव विदुषां शकलीकृतविविधसंशयगणोऽहम् श्लोका 141 षड्भावविरहितोऽहम् षड्गुणरहितोऽहम् अहितरहितोऽहम् षट्कोशविरहितोऽहम् षट्त्रिंशत्तत्त्वजालरहितोऽहम् श्लोका 142 संवित्सुखात्मकोऽहम् समाधिसङ्कल्पकल्पवृक्षोऽहम् संसारविरहितोऽहम् साक्षात्कारोऽहमात्मविद्यायाः श्लोका 143 हव्यमहं कव्यमहं
हेयोपादेयभावशून्योऽहम् हरिरहम् अस्मि हरोऽहम् विधिरहमेवास्मि कारणं तेषाम् श्लोका 144 क्षालितकलुषभयोऽहम् क्षपितभवक्लेशजालहृदयोऽहम् क्षान्ताध्यक्षरसुघटितविविधव्यवहारमूलमहमेव श्लोका 145 बहुभिः किमेभिः उक्तैरहमेवेदं चराचरं विश्वम् शीकरफेन तरङ्गाः सिन्धोरपराणि न खलु वस्तूनि श्लोका 146 शरणं न भवति जननी न पिता न सुता न सोदरा नान्ये परमं शरणमिदं स्याच्छरणं मम मूर्ध्नि देशिकन्यस्थम् श्लोका 147 आस्ते देशिकचरणं निरवधिरास्ते तदीक्षणे करुणा आस्ते किमपि तदुक्तं किमतः परमस्ति जन्म साफल्यम् श्लोका 148 कारुण्यसारसान्द्राः काङ्क्षितवरदानकल्पकविशेषाः श्रीगुरुचरणकटाक्षाः शिशिराः शमयन्ति चित्तसन्तापम् श्लोका 149 कबलितचञ्चलचेतो गुरुतर मण्डूकजातपरितोषा शेते हृदयगुहायां चिरतरम् एकैव चिन्मयी भुजगी श्लोका 150 मयि सुखबोधपयोधौ महति ब्रह्माण्डबुद्बुदसहस्रम् मायामयेन मरुता भूत्वा भूत्वा मुहुस्तिरो धत्ते श्लोका 151 गुरुकरुणयैव नावां प्राक्तनभाग्यानुकूलमारुतया धुस्सह दुःखतरङ्गैस्तुङ्गः संसारसागरस्तीर्णः श्लोका 152 सति तमसि मोहरूपे विश्वमपश्यं तदेतदित्यखिलम् उदितवति बोधभानौ किमपि न पश्यामि किंविदं चित्रम् श्लोका 153 इत्यात्मबोधलाभं मुहुरनुचिन्त्य प्रमोदमानेन प्रारब्धकर्मणोऽन्ते परं पदं प्राप्यते हि कैवल्यम् श्लोका 154 मोहान्धकारहरणं संसारोद्वेलसागरोत्तरणम् स्वात्मनिरूपणम् एतत् प्रकरणम् अन्तर्विचिन्त्यतां सद्भिः इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीशङ्कराचार्यभगवतः कृतौ स्वात्मनिरूपणं सम्पूर्णम्। ॐ क्षमा प्रार्थना यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। ॐ